एकस्मिन् तत्र तुल्यास्य प्रयत्नम् इति यत् सूत्रमस्ति तत्र सावर्ण्यार्थम् इदं सूत्रम् आनीतम्। एकः वर्णः अपरस्य सवर्णः भवति न वा? सावर्ण्यनिर्णयकाले प्रयत्नः द्रष्टव्यो भवति। प्रयत्नश्च द्विधा इति तत्र उक्तम्। यत्नो द्विधा आभ्यन्तरः बाह्यश्च। इतः पूर्वम् अस्माभिः आभ्यन्तरप्रयत्नाः के, उच्चारणस्थानं किम्, एवञ्च द्वयं ज्ञातं चेत् एकः वर्णः अपरस्य सवर्णः भवति न वा? क्वचित् इष्टं सावर्ण्यं भवति, क्वचित् इष्टं सावर्ण्यं न भवति, तदर्थं वचनम् अपेक्षितं। क्वचित् अनिष्टं सावर्ण्यं प्राप्तं, तद्वारणाय प्रयत्नः कृतः। ऋलुवर्णयोः सवर्णविधिः इति वचनम्, अ इति एकं वचनम्, एवञ्च नाज्जलौ इति वचनम् इति एवं रूपेण एते प्रयत्नाः दृष्टाः। एकार ऐकारयोः सावर्ण्यं न भवतु, ओकार औकारयोः अपि न भवतु इति एते विषयाः गताः। तत्सूत्रस्थः एकः विषयः अवशिष्यते, यः व्याकरणे क्वचित् क्वचित् प्रयुज्यते। सः विषयः भवति बाह्ययत्नः। यत्नशब्देन आभ्यन्तरः बाह्यश्च इति आयाति। अयं बाह्यः भवति, तस्मात् तद्विषये प्रयत्न इति शब्दप्रयोगः न भवति, यत्नशब्दप्रयोगः भवति। तत्र किं भवति यत् नाभिदेशात् वायुः ऊर्ध्वं गच्छन् मूर्ध्नि प्रतिहतः भवति। यथा नाभिदेशात् वायुः प्रेरितो भवति, वायुनलिकया उपरि गच्छति, यत् मूर्धास्थानमस्ति तत्र प्रतिहतः भवति। प्रतिहतः भवति चेत् सः वायुः ततः प्रतिहतः भवति चेत् निवृत्तः भवति। यथा कन्दुकः अस्ति, कन्दुकं वयं यदा क्वचित् भित्तौ क्षिपामः तदा तत्र भित्तौ प्रतिहतः भवति। प्रतिहतः सन् स कन्दुकः निवर्तते, निवृत्तो भवति, पुनः आयाति। तद्वत् अत्र अत्र वायुः यदा नाभिदेशात् ऊर्ध्वं गच्छति तदा मूर्ध्नि अभिहतः भवति, ततः निवृत्तो भवति। अयं निवृत्तः अ, अन्तः यत् वायुकोष्ठं वर्तते कोष्ठम् अभिहन्ति। किं कोष्ठम् इति चेत् वायुनलिकायाः कण्ठमणेः, अत्र अयं यः कण्ठमणिः वर्तते काकलकः, तस्मात् अधः एकः भागः वर्तते वायुनलिकायां, स भागः कोष्ठम् इति उच्यते। तत् कोष्ठम् अभिहन्ति, तत्र अभिघातः भवति। प्रतिहतः वायुः पुनः आगत्य तत्र अभिहन्ति। तदा अ, तत्र किं भवति इति चेत् अभिहननेन अत्र अस्माकं यद् गलबिलं वर्तते अथवा यद् विवरं वर्तते, गलबिलम् अथवा विवरं वर्तते, तत्र किं भवति अभिहननेन तद् किञ्चित् उद्घाटितं भवति, विवृतं भवति। तर्हि अत्र वायुः मूर्ध्नि प्रतिहतः निवृत्तः कोष्ठम् अभिहन्ति। तदभिहननेन, तेन अभिहननेन अस्माकं यत् गलबिलं वर्तते कण्ठप्रदेशात् ऊर्ध्वं यावत् अथवा कोष्ठात् आरभ्य अ, ओष्ठं यावत् यत् सम्पूर्णं गलबिलम् अस्ति तत् विवृतं भवति, उद्घाटितं भवति। अयं यद् उद्घाटनम्, अयं यः तदानीं वर्णोच्चारणकाले वायुः उपरि गतः प्रतिहतः पुनः अधः तेन प्रभावः कृतः, एवञ्च गलबिलम् उद्घाटितं। यस्य वर्णस्य काले इदम् उद्घाटनम् अधिकं भवति, उद्घाटनं भवति,
तदानीं तस्य वर्णस्य धर्मः विवारः इति उच्यते। तस्य वर्णस्य धर्मः विवारः। एवञ्च यदा तद् गलबिलं विवृतं भवति तदा तस्मिन् कश्चित् अव्यक्तः शब्दः, अतिस्पष्टो नास्ति, अव्यक्तः शब्दः जायते। स च शब्दः श्वासः इति कथ्यते। तर्हि किं जातं? वायुः उपरि गच्छति, मूर्ध्नि प्रतिहतः भवति, निवृत्तः भवति, कोष्ठं प्रति गच्छति, तत्र अभिघातं करोति, तदा गलबिलं विवृतं भवति। यथा एवं यदि लौकिकोदाहरणं किञ्चित् द्रष्टव्यं तर्हि अ, एवं वायुनलिका अस्ति, वायुनलिकातः वायुः प्रवहति, तस्य मुखे वयं मुखं पिहितं कुर्मः, तस्य मुखं पिधीयते, तत्र हस्तादिकं किमपि स्थाप्यते, तर्हि सः आगच्छन् वायुः तत्र प्रतिहतः भवति। प्रतिहतः भवति चेत् निवृत्तः भवति, तस्य पृष्ठभागे प्रभावः भवति। पृष्ठभागे यः आगमनं नलिकायां प्रभावः भवति, तदा सा नलिका यदि सम्भवं तर्हि किंचित बृहदाकारिका भवितुम् इच्छति। यदि तथा द्रव्यनिर्मिता स्यात् तर्हि सा यथा बलून् उच्यते किल, तत्र वायुपूरणं क्रियते चेत् तत्र तस्य आकारः वर्धते। तद्वद् वायुनलिका आकारः वर्धेत अस्माकं, तथा एवं रूपेण वायुः उपरि गतः, प्रतिहतः, अधः गतः, तदा वायुनलिकायाः उद्घाटनं भवति। तद् उद्घाटनमेव तदा उच्यते गलबिलं विवृतं भवति। एवञ्च तत् यस्य वर्णस्य कृते एवं भवति, तस्य यः वर्णधर्मः भवति, तस्य वर्णस्य यः धर्मः भवति सः विवारः। तदा तत्र कश्चित् अव्यक्तः शब्दः जायते, स च शब्दः श्वासः इति कथ्यते। यदा अयं श्वासः अनुप्रदीयते तदा श्वासध्वनिसङ्गात् अघोषः जायते। अघोषः जायते इत्यस्य अर्थः कः? तर्हि घोषः बोद्धव्यः। घोषः कः भवति? यदा अस्माभिः क्वचित् पर्वतप्रदेशे ध्वनिः क्रियते तर्हि तत्र प्रतिध्वनिः श्रूयते। अयं यः प्रतिध्वनिः सः घोषः, अथवा य, य, यस्मिन् शब्दे प्रतिध्वनिसामर्थ्यं वर्तते। सर्वेषां ध्वनीनां तथा प्रतिध्वनि उत्पादने सामर्थ्यं न भवति। कस्यचित् शब्दस्य अथवा कस्यचित् वर्णस्य प्रतिध्वनिः महान् भवेत्, कस्यचित् वर्णस्य प्रतिध्वनिः अल्पः भवेत्। तस्मात् यस्य वर्णस्य प्रतिध्वनि निर्माण सामर्थ्यम् अधिकं वर्तते सः ध्वनिः, तस्य तस्य वर्णस्य धर्मः भवति घोषः। परन्तु यदा गलबिलं विवृतं भवति, विवारः, तत्र बाह्ययत्नः भवति, तदा तत्र अव्यक्तः शब्दः श्वासः भवति। एवञ्च तत् श्वासध्वनिसङ्गादेव तत्र अघोषः भवति। तस्य वर्णस्य घोषसामर्थ्यं तावन्न भवति, तदेव तत्र उच्यते अघोषः। परन्तु एवम् अभिहननेन यदा गलबिलं विवृतं न भवति, संवृतं किञ्चित् पिहितमेव तिष्ठति, तदा तत्र वर्णधर्मः, यस्य वर्णस्य काले एवं भवति तस्य वर्णस्य धर्मः भवति संवारः। एवं संवृतं यद् गलबिलं तत्र अव्यक्तः शब्दः जायते, स नादः इति उच्यते। नादः अपि वर्णधर्मः एव। नादः कः इति चेत्, यथा घण्टा निनाद्यते, घण्टानिनादेन यदा एकवारं घण्टायाम् आघातः क्रियते तर्हि किञ्चित् कालं स ध्वनिः तिष्ठति, मन्दं मन्दं च भवति, टन् इति एवं रूपेण। एवं ध्वनेः किञ्चित् कालम् एवं स्थितिः, तथा एव स एव नादः इति कथ्यते। तर्हि केषाञ्चित् वर्णानां ये संवाराः भवन्ति, येषां वर्णानाम् उच्चारणकाले गलबिलं संवृतं भवति, तेषां वर्णधर्मः भवति संवारः। संवारः यदा संवृते गलबिले अव्यक्तः शब्दः जायते, स शब्दः नादः इति कथ्यते।
एवञ्च यदा तत्र नादः अनुप्रदीयते तदा नादध्वनिसङ्गात् तत् नादप्रभावात् एव घोषः जायते, प्रतिध्वनिसामर्थ्यं तत्र वर्तते। प्रतिध्वनिसामर्थ्यं सर्वदा प्रतिध्वनिः भवेदिति नापेक्षितं, परन्तु तस्मिन् तथा सामर्थ्यं वर्तते। तस्मात् विवारः श्वासः अघोषः इति एते त्रयः वर्णधर्माः, संवारः नादः घोषः इति एते त्रयः वर्णधर्मः इति एवं रूपेण षट् वर्णधर्माः सन्ति। एते नाविन्येन अस्माभिः अत्र आनीताः आलोचिताः च। तत्र श्वासनादौ अनुप्रदानम् इति वाक्यम् अस्ति। अनुप्रदीयते यदुक्तं तत्र एकं किमपि वचनम् अस्ति। तत्र येषां वर्णानां संवारः श्वास विवारः श्वासः अघोषः इति ये वर्णधर्माः भवन्ति, ते वर्णाः के, येषां च संवारः नादः घोषः भवति ते वर्णाः के इति एवं षड्वर्णधर्माः सन्ति। एवम् अस्माभिः इतः पूर्वं किञ्चित् आलोचितमस्ति, यथा क इति उच्चारणकाले यावान् प्राणः अपेक्षितः भवति ततः अधिकः प्राणः अपेक्षितः भवति ख इति उच्चारणे। क ख उच्चारेण नैव ज्ञायते खकारे अधिकः प्राणः। ततः परं क ख ग घ घ इति वर्णस्य उच्चारणकाले अधिकः प्राणः। तस्मात् यस्य वर्णस्य उच्चारणकाले अल्पप्राणः तस्य स वर्णधर्मः भवति अल्पप्राणः। यस्य वर्णस्य उच्चारणकाले महान् प्राणः अपेक्षितः भवति तस्य अयं बाह्ययत्नः भवति महाप्राणः। इति एवं रूपेण अल्पप्राणः महाप्राणः इत्यपि द्वौ वर्णधर्मौ अथवा आभ्यन्तरयत्नौ अत्र योजनीयौ। पूर्वं षड् आलोचिताः, अधुना एतौ द्वौ इति अष्टौ जाताः। इतः पूर्वम् अस्माभिः उदात्तः अनुदात्तः स्वरितः इति विषये सविस्तरम् आलोचना कृता वर्तते। उदात्त अनुदात्त स्वरिताः इत्यपि बाह्ययत्नाः एव सन्ति। तस्मात् एवम् आहत्य एकादश बाह्ययत्नाः सन्ति। तत्र तद्वचनम् अस्माभिः दृष्टमपि वर्तते। बाह्ययत्नस्तु एकादश एकादशधा इति एवं रूपेण तद्वचनमपि क्वचित् गतं। तत् किञ्चित् पश्यामः कुत्र गतं तदिति। अत्र आनीय स्थापित यत्नो द्विधा कादयो मा बाह्ययत्नस्तु एकादश, अत्र इदं वचनम् अस्ति। किमुक्तमस्ति? अत्र उक्तं बाह्ययत्नस्तु एकादशधा, एकादश प्रकारकः। विवारः संवारः श्वासो नादो घोषो घोषोऽल्पप्राणो महाप्राणो उदात्तानुदात्त स्वरितश्चेति। विवारः संवारः श्वासः नादः घोषः अघोषः अल्पप्राणः महाप्राणः उदात्तः अनुदात्तः स्वरितः च इति एवं एकादश बाह्ययत्नाः सन्ति। केषाम् इति चेत् अत्र इतोपि किञ्चित् आलोचनीयम् अस्ति। केषां ते भवन्ति इति तत्र इदं वचनमस्ति। विसर्गः शशसाः इति येषां विवारः श्वासः अघोषः इति एकं वचनम्। अन्येषां तु नादः संवारः नादः घोषः इति अपरं वचनं। वर्ग इति भवतु, परन्तु अद्य एतद्विषये इतोपि अस्माभिः यदि इदं स्मर्यते माहेश्वरसूत्रे अथवा वर्णमालां यदि पश्यामः, वर्णमालायाम् अत्र क ख च छ ट ठ त थ प फ इति एतेषां प्रदर्शनं कर्तव्यं चेत् एकः प्रत्याहारः कर्तुं शक्यते। स प्रत्याहारः कः स्यात् इति चेत् तत्र खै इति प्रत्याहारः भवति। खै तत्र एते वर्णाः भवन्ति खै इति प्रत्याहारे। एवञ्च श श स इति एते वर्णाः सन्ति अन्ते। तर्हि खै ततः परं श श सर् इति, तर्हि खर् इति प्रत्याहारः भवति। खर् प्रत्याहारे विद्यमानाः सर्वेपि एते दशवर्णाः, एते त्रयः वर्णाः, एतेषां
बाह्ययत्नः कः भवति चेत् विवारः, श्वासः, अघोषः इति एवं रूपेण। एवञ्च तत्र क, च, ट, त, प इति एतेषाम् अल्पप्राणः, ख, छ, ठ, थ, फ इति एतेषां महाप्राणः, एतेषां त्रयाणां महाप्राणः एव भवति। विसर्गः अत्र हकारोऽपि वर्तते, विसर्गोऽपि वर्तते। विकारः विसर्गः तत्र तस्य यः बाह्ययत्नः भवति सः विवारः, श्वासः, अघोषः इति अस्ति। एवञ्च एवं रूपेण तद्विषये ये आलोचना वर्तते इति। अन्येषां विषये यथा ग, घ, ङ इति वर्गाणां तृतीय, चतुर्थ, पञ्चमाः सन्ति। एवञ्च य, र, ल, व वकारोऽपि अत्र योजनीयः। य, र, ल, व अत्र लिखितमस्ति। एतेषां विषये एते सर्वे, एतेषां सर्वेषाम् एवञ्च हकारः अत्र आयाति। तर्हि एते पञ्चदशवर्णाः, य, र, ल, व इति एते चत्वारः, हकारश्च इति पुनः एते पञ्च इति आहत्य विंशतिः वर्णाः सन्ति। तेषां विवारः, नादः, घोषः इति एवं बाह्ययत्नः भवति। तेषु अपि ग, ज, ड, द, ब इति एतेषाम् अल्पप्राणः, घ, झ, ढ, ध, भ इति एतेषां महाप्राणः, पुनः ङ, ञ, ण, न, म इति एतेषाम् अल्पप्राणः। ये अन्तस्थाः सन्ति यरलवाः तेषाम् अल्पप्राणः हकारस्य, पुनः महाप्राणः इति एवं रूपेण बाह्ययत्नाः सन्ति। स्वराणां तु उदात्त अनुदात्त स्वरितः इति एते त्रयः वर्णधर्माः भवन्ति। तस्मात् तत्ते एवञ्च ते आलोचिताः अपि। एकस्य स्वरस्य कदाचित् उदात्तत्वं, कदाचित् अनुदात्तत्वं, कदाचित् स्वरितत्वम् इति एवं रूपेण आलोचना कृता वर्तते। तस्मात् तद्विषये इतोपि पुनः वर्णनस्य आवश्यकता नास्ति। तर्हि इति एवं के वर्णाः केषां कः बाह्ययत्नः इति विषये इयम् आलोचना वर्तते। तर्हि एवं रूपेण बाह्ययत्नविषये इयम् आलोचना अपि अत्र समाप्ता भवति। तस्मात् तुल्यास्य प्रयत्नम् इति सूत्रस्य विषयः प्रायः समाप्तः। किञ्चित् अवशिष्टं चेत् यथा प्रसङ्गं वयं पुनः द्रक्ष्यामः। अद्य अत्रैव विरामः क्रियते। ओम्।